अथ श्रीविष्णुस्तोत्रम्। नमस्ते देवदेवेश, नमस्ते भक्तवत्सल, नमस्ते करुणारासे, नमस्ते नन्दविक्रम, गोविन्दाय सुरेशाय, अच्युताय व्ययाय च, कृष्णाय वासुदेवाय, सर्वाध्यक्षाय साक्षिणे, लोकस्थाय हृदिस्थाय, अक्षरायात्मने नमः। अनन्तायादिबीजाय, आद्यायाखिलरूपिणे, यज्ञाय यज्ञपतये, माधवाय मुरारये, जलस्थाय स्थलस्थाय, सर्वगायामलात्मने, सच्चिद्रूपाय सौम्याय, नमः सर्वाघनाशिने, नमः कालाय कलये, कामितार्थप्रदाय च, नमो दान्ताय शान्ताय, विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय, वेधसे विश्ववासिने, सुराध्यक्षाय सिद्धाय, श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय, नमस्ते मोक्षदायिने, पुरुषोत्तमाय पुण्याय, पद्मनाभाय भास्वते, आग्रेसराय तूलाय, आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय, जितामित्राय जीविने, वेदवेद्याय विश्वाय, नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय, ज्ञानदायाखिलात्मने, धुरन्धराय धुर्याय, धराधाराय ते नमः। नारायणाय सर्वाय, राक्षसानीकवैरिणे, गुह्याय गुह्यपतये, गुरवे गुणधारिणे, कारुण्याय शरण्याय, कान्तायामृतमूर्तये, केशवाय नमस्तेस्तु। नमो दामोदराय च, सङ्कर्षणाय सर्वाय, नमस्त्रैलोक्यपालिने, भक्तप्रिय त्रैलोक्यपालिने, भक्तप्रियाय हरये, नमः सर्वार्तिनाशिने, नानाभेदविभेदाय, नानारूपधराय च, नमस्ते भगवान् विष्णो, पाहि मां करुणाकर। नमस्ते देवदेवेश, नमस्ते भक्तवत्सल, नमस्ते करुणारासे, नमस्ते नन्दविक्रम, गोविन्दाय सुरेशाय, अच्युताय व्ययाय च, कृष्णाय वासुदेवाय, सर्वाध्यक्षाय साक्षिणे, लोकस्थाय हृदिस्थाय, अक्षरायात्मने नमः। अनन्तायादिबीजाय, आद्यायाखिलरूपिणे, यज्ञाय यज्ञपतये, माधवाय मुरारये, जलस्थाय स्थलस्थाय, सर्वगायामलात्मने, सच्चिद्रूपाय सौम्याय, नमः सर्वाघनाशिने, नमः कालाय कलये, कामितार्थप्रदाय च, नमो दान्ताय शान्ताय, विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय, वेधसे विश्ववासिने, सुराध्यक्षाय सिद्धाय, श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय, नमस्ते मोक्षदायिने, पुरुषोत्तमाय पुण्याय, पद्मनाभाय भास्वते, आग्रेसराय तूलाय, आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय, जितामित्राय जीविने, वेदवेद्याय विश्वाय, नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय, ज्ञानदायाखिलात्मने, धुरन्धराय धुर्याय, धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु। नमो दामोदराय च सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रिय त्रैलोक्यपालिने भक्तप्रियाय हरये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणारासे नमस्ते नन्दविक्रम गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगायामलात्मने सच्चिद्रूपाय सौम्याय नमः सर्वाघनाशिने। नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने शूराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तूलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु। नमो दामोदराय च सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रिय त्रैलोक्यपालिने भक्तप्रियाय हरये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणारासे नमस्ते नन्दविक्रम गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगायामलात्मने सच्चिद्रूपाय सौम्याय नमः सर्वाघनाशिने। नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने शूराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तूलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रिय त्रैलोक्यपालिने भक्तप्रियाय हरये नमः। सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणारासे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये। जलस्थाय स्थलस्थाय सर्वगायामलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वाघनाशिने। नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। शूराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तूलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रिय त्रैलोक्यपालिने भक्तप्रियाय हरये नमः। सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणारासे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय। अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगायामलात्मने सच्चिद्रूपाय सौम्याय नमः सर्वाघनाशिने। नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तूलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु। नमो दामोदराय च सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रिय त्रैलोक्यपालिने भक्तप्रियाय हरये नमः। सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणारासे नमस्ते नन्दविक्रम गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगायामलात्मने सच्चिद्रूपाय सौम्याय नमः। सर्वाघनाशिने नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तूलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु। नमो दामोदराय च सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रिय त्रैलोक्यपालिने भक्तप्रियाय हरये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणारासे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगायामलात्मने सच्चिद्रूपाय सौम्याय नमः सर्वाघनाशिने। नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने शूराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तूलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु। नमो दामोदराय च सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हरये नमः सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणारासे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगायामलात्मने सच्चिद्रूपाय सौम्याय नमः सर्वाघनाशिने। नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने शूराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तूलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय। नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु। नमो दामोदराय च सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रिय त्रैलोक्यपालिने भक्तप्रियाय हरये नमः। सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणारासे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगायामलात्मने सच्चिद्रूपाय सौम्याय नमः। सर्वाघनाशिने नमः कालाय कलये कामितार्थप्रदाय च नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते आग्रेसराय तूलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु। नमो दामोदराय च सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रिय त्रैलोक्यपालिने भक्तप्रियाय हरये नमः। सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणारासे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय व्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगायामलात्मने सच्चिद्रूपाय सौम्याय नमः। सर्वाघनाशिने नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तूलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु। नमो दामोदराय च सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हरये नमः। सर्वार्तिनाशिने नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर।